अथ एकादशोऽध्यायः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत् यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमम् मन्यसे यदि तच्छक्यं मया द्रष्टुम् इति प्रभो योगेश्वरत्ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णानि कृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनां मरुतस्तथा बहूनि दृष्टा पूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्चाद्यासचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स चक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा तदो राजन् महायोगेश्वरो हरिः दर्शयामाश पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोव्यथायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतो मुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदं तुतिथा यदि वाः सदृशी साश्य भासस्तस्या महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तम् अनेकधा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा तदः स विस्मयाविष्टो हृष्टरो मा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घां ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वां मुरुगांश्च दिव्यां अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्ता दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता
Vidanta Pantam Dvayo Prativyo Ridamantaram Hi Vyaptam Dvayekena Dishascha Sarvah Drishtvadbhutam Rupam Ugram Tavedam Lokatrayam Pravyatitam Mahatman Amihi Tvam Sura Sangha Vishanti Svastiti uktva maharshi siddha sanghah Stuvanti tvam stuti bhi pushkala bhi Rudraditya vasavo yecha sadhya Vishveshvinau marutas chosma pascha Gandharva yaksha sura siddha sanghah Vikshante tvam vismitas chaiva sarve Rupam mahate bahuvatra netram Mahabaho bahubahu rupadam Bahudaram bahudamshtra karalam Drishtva lokah pravyaditas tadaham Nabhas prasham dittam aneka varnam Vyaktananam ditta vishala netram Drishtva hitvam pravyaditantaratmam Dhritim navindam ishamam cha vishnu Damshtra karalani chate mukhani Drishtvaiva kala nala sannibhani Disho na jane nala bhecha sharma Prasida devesha jagan nivasa Ami chatvam dhritarashtrasya putra Sarve sahaiva vanipala sanghai Bhishmo drona suta putras tadhaso Sahasmadiyai rapiyodha mukhyai Bhadrani te dvarmana vishanti Damshtra karalani bhayanakani Kechet viladna dashanantareshu Sandrashyante churnitai ruttamangaihi Yadhanadinam bahavombu vega Samudrameva abhimukhadravanti Tadhatavami narlokavira Vihanti vatrani abhivachvalanti Patanga Vishantinashaya Samriddha Vegaha Tathaiva Nashaya Vishantiloka Tavapi Vatrani Samriddha Vegaha Leliya Sekra Samana Samanta Lokan Samagram Vadanai Jvalapihi Tejo Bhirapurya Jagat Samagram Vasastavograha Pratapanti Vishnu Akyahimeko Bhavanugrarupo Namostu Te Deva Varaprasida Vignatum Icchami Bhavantamadhyam Nahi Prajanami Tava Pravrittim Shri Bhagavan Vachra Kalosmi Lokakshaya Krit Pravrutho Lokan Samahartumiha Pravrittaha Rite Pitvanna Bhavishyanti Sarve Ye avastitaha pratyani keshu yodaha Tasmatvam uttishta yasho labhasva Jitva shatrun bhuntva rajyam samritham Mayai vaite nihitaha purvameva
निमित्तमात्रं भव सव्यसाचिनी द्रोणं च भीष्मं च जयद्रथं च कर्णं तधान्यानपि योद्धवीरान् मया हतांस्त्वं च हि मां व्यतिष्ठ युद्धस्वजेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेशा तव प्रतीत्या जगत्प्रहर्षयति अनुरुच्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्छते नमे नमरेन् महात्मन् गरीयसे ब्रह्मणोऽपीतिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुष पुराणस्त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमो अग्निर्वरुणशशाङ्कः प्रजापतिस्त्वं प्रतिपतामहश्च नमो नमस्तेस्तु सहस्र कृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरुस्तात् अथ पृष्ठतस्ते नमोऽस्तु ते सर्वतः एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादा प्रणयेन वापि यच्छावः सार्धमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवापि अच्युत तत्समक्षं तत्क्षमये त्वाम् अहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरोर्गरीयान् न त्वत्समोऽस्ति अप्यधिकः कुतोऽन्य लोकत्रयेऽपि अप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीत्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्हसि देव षोडुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शया देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं वि
विश्वमनन्तमाद्यं यन्मे त्वदं येन दृष्टः पूर्वम् न वेदयज्ञाद्यदेन दानैर्न चक्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यमहं नृलोके द्रष्टुं त्वदनन्येन कुरो प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृण्ममेदं व्यापेतभिप्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इति अर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवापि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन चेच्यया शक्य एवं विभो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वु अनन्यशक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टिं च परं तप मत्कर्म कृत् मत्परमो मत्पत्ताः सङ्गवर्जितः सर्वभूतेषु यस्समामिति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नामः एकादशोऽध्यायः हरे कृष्णा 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 हरे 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 राम हरे